श्री गणेशाय नमः। ॐ देवी कुष्माण्डाय नमः। सुरासम्पूर्णकलशं रुधिरापलुतमेव च ददाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्दार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयं मृदुहास्य नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगं कुचां कोमलाङ्गी समेरुमुखी श्रीकटिं निम्ननाभिनितम्बनीं दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं जयं दाधनदा देवी कुष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणी त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी देवी कुष्माण्डे प्रणमाम्यहं। चराचरेश्वरी त्वं हि कुष्माण्डे प्रणमाम्यहं। हंसरे मे शिरः पातु कुष्माण्डे भवनाशिनी। हसलकरी नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कूमबीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिरापलुतमेव च ददाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्दार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयं मृदुहास्य नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगं कुचां कोमलाङ्गी समेरुमुखी श्रीकटिं निम्ननाभिनितम्बनीं दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं जयं दाधनदा देवी कुष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणी त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी देवी कुष्माण्डे प्रणमाम्यहं। चराचरेश्वरी त्वं हि कुष्माण्डे प्रणमाम्यहं। हंसरे मे शिरः पातु कुष्माण्डे भवनाशिनी। हसलकरी नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कूमबीजं सर्वदावतु। सुरासम्पूर्णकलशं। रुधिरापलुतमेव च। ददाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्दार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां। कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्य नानालङ्कारभूषितां। मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। परफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगं कुचां। कोमलाङ्गी समेरुमुखी श्रीकटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं। जयं दाधनदा देवी कुष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणी। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी। परमानन्दमयी देवी कुष्माण्डे प्रणमाम्यहं। चराचरेश्वरी त्वं हि कुष्माण्डे प्रणमाम्यहं। हंसरे मे शिरः पातु कुष्माण्डे भवनाशिनी। हसलकरी नेत्रे च हसरोश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुमबीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिरापलुतमेव च। ददाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्दार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां। कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्य नानालङ्कारभूषितां। मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां। परफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगं कुचां। कोमलाङ्गी समेरुमुखी श्रीकटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं। जयं दाधनदा देवी कुष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणी। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी। परमानन्दमयी देवी कुष्माण्डे प्रणमाम्यहं। चराचरेश्वरी त्वं हि कुष्माण्डे प्रणमाम्यहं। हंसरे मे शिरः पातु कुष्माण्डे भवनाशिनी। हसलकरी नेत्रे च हसरोश्च ललाटकं। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुमबीजं सर्वदा। सुरासम्पूर्णकलशं रुधिरापलुतमेव च। ददाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्दार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयं मृदुहास्य नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगं कुचां कोमलाङ्गी समेरुमुखी श्रीकटिं निम्ननाभिनितम्बनीं दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं जयं दाधनदा देवी कुष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी देवी कुष्माण्डे प्रणमाम्यहम्। चराचरेश्वरी त्वं हि कुष्माण्डे प्रणमाम्यहम्। हंसरे मे शिरः पातु कुष्माण्डे भवनाशिनी हसलकरी नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इंद्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कूमबीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिरापलुतमेव च ददाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्दार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयं मृदुहास्य नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगं कुचां कोमलाङ्गी समेरुमुखी श्रीकटिं निम्ननाभिनितम्बनीं दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं जयं दाधनदा देवी कुष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी देवी कुष्माण्डे प्रणमाम्यहम्। चराचरेश्वरी त्वं हि कुष्माण्डे प्रणमाम्यहम्। हंसरे मे शिरः पातु कुष्माण्डे भवनाशिनी हसलकरी नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इंद्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कूमबीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिरापलुतमेव च ददाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्दार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्य नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगं कुचां कोमलाङ्गी समेरुमुखी श्रीकटिं निम्ननाभिनितम्बनीं दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं जयं दाधनदा देवी कुष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणी त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी देवी कुष्माण्डे प्रणमाम्यहं। चराचरेश्वरी त्वं हि कुष्माण्डे प्रणमाम्यहं। हंसरे मे शिरः पातु कुष्माण्डे भवनाशिनी हसलकरी नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इंद्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुमबीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिरापलुतमेव च ददाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्दार्धकृतशेखरां सिंहरूढा अष्टभुजा कुष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदा जपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्य नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्त कपोलां तुगं कुचां कोमलाङ्गी समेरुमुखी श्रीकटिं निम्ननाभिनितम्बनीं दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं जयं दाधनदा देवी कुष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणी त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी देवी कुष्माण्डे प्रणमाम्यहं। चराचरेश्वरी त्वं हि कुष्माण्डे प्रणमाम्यहं। हंसरे मे शिरः पातु कुष्माण्डे भवनाशिनी हसलकरी नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इंद्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुमबीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिरापलुतमेव च ददाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डा रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्दार्धकृतशेखरां। सिंहरूढा अष्टभुजा कुष्माण्डा यशस्विनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां। कमण्डलु चाप बाण पद्म सुधा कलश चक्र गदा जप वटीधरां। पटाम्बर परिधानां कमनीयां मृदुहास्य नानालङ्कार भूषितां। मञ्जीरहार केयूर किङ्किणी रत्नकुण्डल मण्डितां। परफुल्लवदनां चारु चिबुकां कान्त कपोलां तुगं कुचां। कोमलाङ्गी समेरुमुखी श्रीकटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं। जयं दाधनदा देवी कुष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी। परमानन्दमयी देवी कुष्माण्डे प्रणमाम्यहम्। चराचरेश्वरी त्वं हि कुष्माण्डे प्रणमाम्यहम्। हंसरे मे शिरः पातु कुष्माण्डे भवनाशिनी। हसलकरी नेत्रे च हसरोश्च ललाटकम्। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुमबीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिरापलुतमेव च। ददाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्दार्धकृतशेखरां। सिंहरूढा अष्टभुजा कुष्माण्डा यशस्विनीं। भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां। कमण्डलु चाप बाण पद्म सुधा कलश चक्र गदा जप वटीधरां। पटाम्बर परिधानां कमनीयां मृदुहास्य नानालङ्कार भूषितां। मञ्जीरहार केयूर किङ्किणी रत्नकुण्डल मण्डितां। परफुल्लवदनां चारु चिबुकां कान्त कपोलां तुगं कुचां। कोमलाङ्गी समेरुमुखी श्रीकटिं निम्ननाभिनितम्बनीं। दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं। जयं दाधनदा देवी कुष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी। परमानन्दमयी देवी कुष्माण्डे प्रणमाम्यहम्। चराचरेश्वरी त्वं हि कुष्माण्डे प्रणमाम्यहम्। हंसरे मे शिरः पातु कुष्माण्डे भवनाशिनी। हसलकरी नेत्रे च हसरोश्च ललाटकम्। कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा। पूर्वे पातु वैष्णवी इन्द्राणी दक्षिणे मम। दिग्विदिक्षु सर्वत्रैव कुमबीजं सर्वदावतु। सुरासम्पूर्णकलशं रुधिरापलुतमेव च। ददाना हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। या देवी सर्वभूतेषु मा कुष्माण्डारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्दार्धकृतशेखरां। सिंहरूढा अष्टभुजा कूष्माण्डा यशस्वनीं भास्वरभानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलु चाप बाण पद्म सुधा कलश चक्र गदा जप वटीधरां पटाम्बर परिधानां कमनीयां मृदुहास्य नानालङ्कार भूषितां मञ्जीरहार केयूर किङ्किणी रत्न कुण्डल मण्डितां परफुल्लवदनां चारु चिबुकां कान्त कपोलां तुगं कुचां कोमलाङ्गी समेरुमुखी श्रीकटिं निम्ननाभिनितम्बनीं दुर्गतिनाशिनी त्वं हि दरिद्रादिविनाशिनीं जयं धा देवी कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणी त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी देवी कूष्माण्डे प्रणमाम्यहं। चराचरेश्वरी त्वं हि कूष्माण्डे प्रणमाम्यहं। हंसरे मे शिरः पातु कूष्माण्डे भवनाशिनी हसलकरी नेत्रे च हसरोश्च ललाटकं कौमारी पातु सर्वगात्रे वाराही उत्तरे तथा पूर्वे पातु वैष्णवी इंद्राणी दक्षिणे मम दिग्विदिक्षु सर्वत्रैव कुमबीजं सर्वदावतु।